परितिः धन्वनो हेतिरस्मान् वृणक्तु विस्मतः अथो यशुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय रुद्राय क्षेत्राणां पतगे नमो नमः सूताय हन्त्याय गमनानां पतगे नमो नमो रोहिताय स्थपतये वृक्षाणां पतगे नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतगे नमो नमो भवन्तके वारिवस्कृताय औषधीनां पतगे नमो नमः उच्चैर्घोषाय क्रन्दगते भक्तीनां पतगे नमो नमः कृष्णपीताय गतापते सत्त्वनां पतगे नमः नमः सहमानागिनिभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभवे नमो भवे नमः शङ्कराय नमस्कराय नमः शिवाय शिवतराय च नमस्तीर्थ्याय स्थूल्याय नमः पार्याय च वार्याय नमः प्रतरणाय चोत्तरणाय नमः आचार्याय च लाद्याय नमः शिष्ट्याय च भेर्याय नमः सकत्याय प्रवाहयाय च नमः इन्द्रियाय नमः नमः किगोशिलाय च क्षिगनाय नमः कपर्दने च पुलस्तये नमो गोष्ठ्याय गृह्याय नमः स्थलित्याय गेह्याय नमः काट्याय कप्परेष्ठाय नमो हृदयाय निवेश्याय नमः पागुं सत्याय नमस्याय नमः सुष्ट्याय हरित्याय नमो लोभ्याय लभ्याय नमो ऊर्व्याय सूर्व्याय नमः पद्याय पर्णसत्याय नमो पवरमायुष्मानो गोषुमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभामितो मधेह विष्णुन्दो नमसा विधेमते आरात्ते गोघ्र उदपूर्षघ्ने क्षयद्वीरागसुमश्रुतं गर्तसदञ्जुवानं मृगन्न भीममुपहत्नमुग्रं गृढाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतरवृत्तपरिद्वेषस्य दुर्मदरखागोः अवस्थिरामघवद्भ्यस्तनुष्वमेधवस्तोगागनगाय मृणगा मेधुस्तमशिवतमशिवो न स्वमना भव परमे वक्षाभिखण्डितानि कृत्यं वसान आचरपिनाकं भरदागहितविलोहित नमस्तेऽस्तु भगवः यादिनः ये अन्येषु विद्धियन्ति पात्रेषु उपदोजनानो ये पथामथर्क्षय इनमृता यद्युतः ये तीर्थानि प्रचरन्ति सुगानन्दो निषङ्गिणः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितिष्ठिरे तेषागुं सहस्रयोजने पथन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिविगेशामन्नं वातो मरुषमशमस्तेभ्यो दशप्राचेर् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानि मृद्गोर्मुक्षीयमामृताः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानि मृद्गोर्मुक्षीयमामृ भामश्च मेमश्च मेम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे पृथिमा च मे वर्ष्मा च मे द्राभुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे ऋषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्कमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च अर्थं च अर्थिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सिञ्च मे मतिश्च मे प्रियं च मे कामश्च मे कामश्च मे सोमनस् शीलं च मे नयश्च अर्थं च मे मृतं च मे इक्ष्वं च मे नामयच्च मे जीवादुश्च मे दीर्घाकुत्वं च मे मित्रं च मे भयं च मे सुतं च मे सकनं च मे सौषा च मे सुदनं च मे ऊर्च मे वंशान्दिस्सान्दिस्सान्दिः एते सहस्रमगतं वासान्मृत्कोमत्याजहन्तवेतान् यज्ञस्य मागजा सर्वानमगजामहि मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रोमा विशान्तकः तेनान्नेनात्यागस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि शरवणभवार्पणमस्तु पार्थं ज्वलते ज्योतिरहमस्मै ज्योतिर्ज्वलति ब्रह्माहमस्मै योऽहमस्मै ब्रह्माहमस्मै अहमस्मै ब्रह्माहमस्मै अहमेवाहमाङ्गुहं दत्तामरुणश्च मन्युः भिजं दधानाहृदयेषु शत्रवः पराजितासो अपरिलयशीतनोऽस्तु ज्योतिस्नानं समर्पयामि फलोदकस्नानं समर्पयामि मङ्गलकल्याणं समर्पयामि पञ्चामृतस्नानं समर्पयामि सफलानन्तरं शुद्ध आचमनीयं समर्पयामि